ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिये वरवरदा सर्वजनं मे वसमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिये वरवरदा सर्वजनं मे वसमानय स्वाहा। ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतिये वरवरदा सर्वजनं मे वसमानय स्वाहा। ओम ऐं कैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा स्वाहा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा। ओम ऐं कैलरीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं
रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं त्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा
ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं सकलह्रीं सौः सकलाह्रीं क्लीं
रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयला ह्रीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयला ह्रीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयला ह्रीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयलीं क्लीं असकालह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्य प्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा
ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धर्माञ्जप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धर्माञ्जप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धर्माञ्जप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा
ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा स्वाहा ओम रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि साम्राज्यं देहि मे सदा स्वाहा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं कैयैल ह्रीं क्लीं सकलह्रीं सौः सकलाह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी
राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं क्लीं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा स्वाहा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि साम्राज्यं देहि मे सदा ओम ऐं ह्रीं क्लीं सकलह्रीं सौः सकला ह्रीं श्रीं रक्षमां शरणे देवी धनधान्यप्रदायिनी राज्यं देहि धनं देहि स्वर्णनिधिं देहि